संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृतवार्ताः श्रोतुं सम्प्रति वार्ताः श्रूयन्ताम्। प्रधानिना ब्रूनै सिंगापुरयोः प्रवासः नवदेहली। भारतस्य प्रधानी श्री नरेंद्र मोदी ब्रूनै सिंगापुरयोः त्रिदिनात्मकम् अधिकृत संदर्शनाय प्रवासं गच्छति। सुल्तान हाजी हसनल बोल्किया वर्यस्य आह्वानांगतया मंगलवासरे प्रधानी ब्रूनै देशाय अगच्छत्। प्रधानिनो ब्रूनै संदर्शने भारतस्य प्रथम द्विपक्षीय संभाषणं भवति। बुधवासरे सिंगापुरस्य प्रधानी लॉरेंस वांग वर्यस्य आह्वानानुसारं द्विदिनात्मकं सिंगापुरस्य प्रवासं करिष्यति। अस्मिन् संदर्शने ब्रूनै वर्येण सह भारतस्य ऐतिहासिकं बान्धव्यम् अनुवर्तयितुं तथा सिंगापुर देशस्य कार्यतन्त्रस्य प्रतियोगस्य बलवर्धनाय विश्वासं व्यक्तीकृतवान्। द्वौ देशौ भारतस्य एक्ट ईस्ट पॉलिसी तथा इंडो पैसिफिक विजन इत्याख्ये प्रमुखौ प्रतियोगिनौ। उभय देशयोः अध्यक्षौ मेलितुम् इच्छुकोऽस्मि इति श्री नरेंद्र मोदी अवदत्। श्रोतारः, अग्रिम वार्तां वयं ध्यानेन पुनः शृणुमः। रथोत्सवः आरब्धः जाना। श्रीलंका देशस्य जाना नगरे स्थिते नल्लूर कंद स्वामिनः देवालये वार्षिक रथोत्सव आरब्धः। सहस्रशः भक्ताः देवालयस्य प्रांगणे उत्सव वैभवं साक्षात्कर्तुम् आगच्छन्। सेप्टेम्बर् मासस्य प्रथम दिनाङ्के तिरुविझानामकः प्रधान उत्सवः आचर्यते। भक्ताः भगवतः कार्तिकेयस्य प्रतिमां वहन्तः स्तोत्राणि अगायन् संकीर्णतया अलङ्कृतं रथं ते आकर्षन्। देवालयस्य प्राथमिकदेवस्य रथोत्सवं द्रष्टुं प्रपञ्चस्य विविध देशेभ्यः भक्ताः आगताः आसन्। नल्लूरु कंदस्वामी देवालयः युद्धस्य विजयस्य च संकेतः वर्तते। वार्षिकोत्सवः 25 दिनपर्यन्तं प्रचलिष्यति। अस्मिन् उत्सवे सांप्रदायिकाः कलाप्रकाराः प्रदर्शयन्ति। विविध पृष्ठभूमितः प्रवृद्धान् तमिलजनान् एकीकर्तुम् असौ उत्सवः भृशं सहकरोति। श्रोतारः, वयं पुनः नूतनवार्तां पश्यामः। प्रतिभटना निरताः इस्रेल देशे गाजा प्रदेशस्थाः वशीकृत नागरिकाः प्रतिप्रेषणीयाः। एवमेव हमास समूहेन सह युद्धम् अन्तयित्वा कदनविरामः घोषणीयः। तदर्थं वार्तालापः क्रियेत इति आग्रहं कुर्वाणाः नागरिकाः सेप्टेम्बर् मासस्य प्रथम दिनाङ्कात् प्रतिभटनानिरताः सन्। समस्ते देशे अनेकत्र मार्गयात्राः क्रियमाणाः सन्ति। इस्रेल देशस्य रक्षणादलीयाः शरणां वशीकृतजनानां तवान् न युञ्जाम इति अघोषयत्। तदारभ्य प्रतिभटना समारब्धा। आरात्रं प्रतिभटना अनुवर्तिता। प्रतिभटनायाङ्गतया देशे चित्रमन्दिराणि, वस्तु संग्रहालयाः, विश्वविद्यालयाः, उपाहार मंदिराणि, वाणिज्य केन्द्राणि च पिहितानि आसन्। पुनः मुख्य वार्तां वयं शृणुमः। चलचित्ररंगे स्त्रीणां शोषणं मा भूत्। तिरुअनन्तपुरम हेमा समितिः मलयाचल चित्ररंगस्य दोषान् प्रकटितवती। केचन नटा निर्देशकाश्च नटीनां शोषणं कुर्वन्ति इति ज्ञायते। राधिका नाम्नी नटी च एतद्विषये नटानां दौर्जन्यं प्रकाशितवती। एतद् दौर्जन्यं मलयाल चित्ररंगे एव न अपि तु सर्वभाषाणां चलचित्ररंगे प्रचुरम् इति बहवो वदन्ति। इमां शोषणं निवारयितुं सर्वकारेण नियमाः कर्तव्याः। न केवलं चलचित्ररंगे अपि तु सर्वत्र स्त्रीणां स्वातन्त्र्यं रक्षणीयं, तासां योगक्षेमं सर्वकारेण वोढव्यं। प्रिय श्रोतारः, अग्रे वयं पुनः शृणुमः। बुलडोजर न्यायाय सर्वोच्चेनाक्रोशः नवदेहली।
गंभीर प्रकरणस्य आरोपिणां गृहेषु बुलडोजर प्रावेश्य ध्वंसकरणं केचन राज्य सर्वकाराः कुर्वन्तः सन्ति। एतादृशीं बुलडोजर न्याय नीतिं प्रदेश सर्वोच्च न्यायालयः तीव्राक्रोशं प्राकटयत्। अपराध प्रकरणे कश्चन आरोपी भवति चेत् तस्य गृहस्य भञ्जनं कथं क्रियेत? यदि सः अपराधिनी चेत् अपि गृहस्य ध्वंसनात् पूर्वं नियमपालनं कार्यमिति सर्वोच्च न्यायालयो वदति। अस्मिन्नेव सन्दर्भे स्वयं सर्वोच्च न्यायालयः यस्मै अपि अनधिकृतस्य भवनस्य रक्षणं न करोति तादृश अक्रम भवन निर्माण विषये मार्गसूची सर्वोच्च न्यायालयेन रचयिष्यत् इति न्यायमूर्तिनो बी.आर. गवाई के.वी. विश्वनाथन अवदताम्। प्रिय मित्राणि, वयम् अग्रे पुनः प्यारालिम्पिक्स पदकधारा प्यारिस् नगरे प्रवृत्ते प्यारालिम्पिक्स क्रीडाकूटे भारतस्य पदक मृगयानुवर्तिता। सोमवासरे भारतस्य क्रीडालवः 6 पदकानि प्राप्नुवन्। पिच्चा कन्दुक क्रीडा स्पर्धायां नितेश कुमारः स्वर्णपदकम् आप्नोत्। तथैव पिच्चा कन्दुक स्पर्धायां कर्णाटकस्य क्रीडालोः सुहास यतिराजा तुलसी मतिश्च रजतपदके मनीषा रामदासस्य कांस्यपदकं चाप्नुवन्। धनुर्विद्यायां शीतलदेवी कांस्यपदकं, चक्रक्षेपणे योगेशः रजतपदकम् अलभत। आहत्य भारतीय क्रीडालवः 12 पदकानि प्राप्नुवन्। प्रिय मित्राणि, नूतनवार्तां वयं पुनः पठामः। आप्शासकस्य बन्धनं। नवदेहली अक्रमधनस्य वर्गान्तरण आरोप प्रकरण संबंधे आप्शासकम् अमानतुल्ला खान ईडी विभागस्य अधिकारिणो सोमवासरे बन्धनम् अकुर्वन्। देहल्याः ओक्ला प्रदेशे खान निवासे परिशोधनं कृत्वा ततः अक्रम धन वर्गान्तरण नियमे खान बन्धितः। खान विरुद्ध वक्फ बोर्ड सीबीआई प्रति आरोपं पञ्जीकृतवान्। आयस्य अपेक्षया अधिकः स्वत्वेन युतोऽस्ति इति देहली भ्रष्टाचार विरोधी शाखा अपि एतस्योपरि आरोपं कृतवती। एतद्विषये विचारणाम् आगन्तुं 10 वारं सूचनाः दत्ताः चेदपि खान विचारणं नागच्छत् इति सोमवासरे बन्धितोऽजम्। प्रिय मित्राणि, शृणुमः, वयं श्रवणं कुर्मः नूतनवार्ताम्। मणिपुर प्रान्ते ड्रोणाक्रमणं कांगपोक्षी। मणिपुर राज्यस्य कांगपोक्षी मण्डलस्य पर्वतोपरि प्रदेशात् अधोभागे विद्यमानस्य सेजम चिरांग ग्रामस्योपरि उग्राः यथेच्छं गोलकास्त्राणां प्रयोगम् अकुर्वन्। तदा भद्रतादलीयाः प्रत्याक्रमणम् अकुर्वन् इति आरक्षकाधिकारी असूचयत्। स्थलम् एतत् कौद्रुक प्रदेशतः 3 किलोमीटर दूरे वर्तते। भानुवासरे एतादृशे ड्रोणस्फोटक गोलकास्त्राक्रमणे 2 मरणं प्राप्य 9 जनाः व्रणिताः आसन्। पुनश्च हिंसाचारो वर्धित्वा 23 वर्षीयां महिलां संयोज्य 3 व्रणिताः। सोमवासरे सायं वसति प्रदेशे ड्रोन साधनेन स्फोटकद्वयस्य निवारणं कृतम्। चामुंडा शैले धूमपानादि निषेध। मैसूरु मंडल प्रवासाय मुख्यमंत्री सिद्धरामय्य चामुंडा शैलं समदर्शयत्। चामुंडेश्वरी क्षेत्राभिवृद्धे प्राधिकारस्य प्रथम सभायां चामुंडी शैले धूमपान मद्यपानं गुटखा विक्रयणस्य निषेधम् अकरोत्। चामुंडी दर्शन समये चरवाण्यापि निषेधः कृतोऽस्ति इति अघोषयत्। समाधान योजना अबुधाबी यूनाइटेड एमिरेट्स देशस्य सर्वकारः सेप्टेम्बर मासात् आरभ्य मासद्वयपर्यन्तं स्थीयमानां क्षमादान योजनाम् अघोषयत्। अनेन उपक्रमेण भारतीय प्रजाभिः सह इतरदेशानां निवासिनः स्वदेशान् प्रति गन्तुं शक्नुवन्ति अथवा तेषां निवासस्थितिं क्रमबद्धां कर्तुम् अपि सर्वकारः शक्नोति। दुबई नगरे अबुधाबी नगरे च वर्तमानेषु भारतीय दूतावास कार्यालयेषु भारतीयानां प्रोत्साहनाय योजना नितरां सहकरिष्यति।
तदर्थम अनेके क्रमाः योजनायां संयोजिताः सन्ति। प्रियमित्राणि, पठामः वयं नूतनवार्ता। इस्लाम मतान्तरणाय वैद्येन पीडा उडुपी कर्णाटकस्य उडुपी मण्डले वैद्यः इस्लाम मताय मतान्तरणाय पीडां कृतवान् इषि कृतवान् निशि आरक्षकेण बन्धितः इति आरक्षकेण बन्धितः मोहम्मद ज्ञानिश खान 27 वर्षीयः बन्धितः आरोपी मणिपाल विद्यालयस्य वैद्य विद्यार्थिनः आरोपिणं विरुद्ध्य आवेदनं कृतवन्तः। अत्रत्याः विद्यार्थिन्यः वैद्य विद्याभ्यासाय देहली राजस्थानात् आगता आसन्। अद्वैत श्री क्षेत्र श्रृंगेरी पुस्तकस्य लोकार्पणम्। मैसूरु अद्वैत श्री क्षेत्र श्रृंगेरी पुस्तकस्य द्वितीयावृत्तेः लोकार्पणम्। मैसूरु यदुराज वंशस्थस्य कोडगु मैसूरु सांसदस्य श्री यदुवीर कृष्णदत्त चामराज ओडेयर वर्यस्य करकमलेन संजातम्। मैसूरु नगरस्य श्री शंकर मठस्य धर्माधिकारी श्री एच रामचंद्र, अंकन लेखक डॉक्टर वी रंगनाथ, श्रीमती कल्पना, श्रीमती एस मंजुला, डॉक्टर ए एस करुणा लक्ष्मी, श्री के एस वेंकटेश, पुस्तकस्य लेखक ब्राह्मण संघस्य उपाध्यक्षश्च श्री नम कंठकुमारः उपस्थिताः आसन्। प्रियमित्राणि, अग्रिमवार्तां वयं पुनः शृणुमः। अद्यतनीयाः सर्वाः वार्ताः अत्रैव समाप्यन्ते। मिलामः वयं सर्वे पुनः श्वः अभिनववार्ताभिः सह। अद्य अत्रैव विरमामः। नमः संस्कृताय। जयतु संस्कृतम, जयतु भारतम। साथियों, पहली बार आप इस चैनल को देख रहे हो तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे और यूं ही आप प्रतिदिन संस्कृत में समाचार सुनते रहें एवं अपने ज्ञान वर्धन का विकास करें।